எல்லாருமே సంకల్ప ముద్రలో ఒకందుకోంగో. మీ యొక్క గోత్రములు, నామధేయ నక్షత్రము, మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పాన్ని చేయండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని చేయండి. సంకల్ప విధానం తెలియని వారు అమ్మవారిని, స్వామివారిని ప్రార్థన చేయండి. உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசுல ஒரு வாட்டி சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் மனோவாஞ்சத பலசித்தியர்த்தம் ராஜத்வாரே சர்வகாரிய அனுகூலதா சித்தியர்த்தம் ஆரோக்கிய திருடகாத்திர வஜ்ரசரீராபிவிருத்தியர்த்தம் லோகக்ஷேமார்த்தம் ஸ்ரீ பத்மாவதி ஸ்ரீனிவாச கிருபாகடாட்ச சித்தியர்த்தம் கல்யாண மகோத்சவம் ஆச்சாரிய முகேன அத்ய கரிஷ்யே சர்வம் ஸ்ரீ வெங்கடேஷார்ப்பணமஸ்து. கோவிந்தா. पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलयताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व. कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यर्चतार्कसदृशीं परमाङ्कसंस्थां ध्यायेद्विधीशनुतपादयुगां जनित्रीं. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ, ಸುಸ್ವಾಗತ. ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಬಹಳ ಸುಂದರವಾದ ರೀತಿಯಿಂದ ಅಲಂಕೃತರಾಗಿ ಸಿಂಹಾಸನದಲ್ಲಿ ವಿರಾಜಿಸುತ್ತಾ ಭಕ್ತ ಕೋಟಿಯನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಇದ್ದಾರೆ. ಆ ಸಿಂಹಾಸನದ ಪಕ್ಕದಲ್ಲಿಯೇ ಶ್ರೀನಿವಾಸ ದೇವರು ಕೂಡ ಮತ್ತೊಂದು ಸಿಂಹಾಸನವನ್ನು ಅಧಿರೋಹಿಸಿ ಸುಂದರವಾದ ರೀತಿಯಲ್ಲಿ ಅಲಂಕೃತರಾಗಿ ಭಕ್ತರೆಲ್ಲರನ್ನೂ ಕೂಡ ಅನುಗ್ರಹಿಸ್ತಾ ಇರುವಂತಹ ದೃಶ್ಯ. ಇಂತಹ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೂ ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಪಾಂಚರಾತ್ರ ಆಗಮುಕ್ತ ಪ್ರಕಾರವಾಗಿ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಅಂತಹ ಆ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಬಂದ ಭಕ್ತರೇನಿದ್ದಾರೆ ಅವರಿಂದ ಸಂಕಲ್ಪವನ್ನು ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಮಾಡಿಸಿದ್ದಾರೆ. ಸಂಕಲ್ಪ ಮಾಡಿದ ನಂತರ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದೊಂದಿಗೆ ಕಲ್ಯಾಣೋತ್ಸವವನ್ನು ಆರಂಭಿಸ್ತಾ ಇದ್ದಾರೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸ್ತಾ ಇರುವಂತಹದ್ದು. ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವೇ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಎಂಬುದಾಗಿ ಕರೆಸಿಕೊಳ್ಳಲ್ಪಡುತ್ತದೆ. ಶ್ರೀನಿವಾಸ ದೇವರ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ತಾರೆ. ತದನಂತರ ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟಿ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೂ ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿಯನ್ನು ಇರಿಸಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಬಹಳ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ಲೋಕ ಕಲ್ಯಾಣವನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾ ವಿಶಿಷ್ಟವಾಗಿರುವಂತಹ ಆ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ಕೈಯಲ್ಲಿ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕಟ್ಟ ಕಡೆಯಲ್ಲಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ಆಚರಿಸಿ ನಂತರ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಅರ್ಪಿಸಿ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನಕ್ಕೆ ಅರ್ಪಿಸುವುದು ಅಥವಾ ಸಮೀಪದಲ್ಲಿಯೇ ಇರಿಸಿ ಪೂಜೆಯನ್ನು ಮುಂದುವರಿಸುತ್ತಾ ವಿಶೇಷವಾಗಿ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕುರಳಿಗೆ ಆ ಮಾಂಗಲ್ಯವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಾಂಗಲ್ಯ ಧಾರಣೆಯನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ. ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ, ವಿಶೇಷವಾಗಿ ಅಕ್ಷತಾರೋಪಣೆಯ
ನಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ ಇವುಗಳನ್ನೆಲ್ಲವನ್ನು ಕೂಡ ನಾವು ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಇದ್ದರೆ ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಈ ವಿಶಿಷ್ಟವಾದಂತಹ ಕೈಂಕರ್ಯವನ್ನು ವೀಕ್ಷಿಸುವ ಭಾಗ್ಯವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ. ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿ ಸೌಹಾರ್ದತೆಯಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವ ಭಾಗ್ಯವನ್ನು ಪಡೆದುಕೊಂಡು ವಿಶೇಷವಾಗಿ ತಾಯಿಯ ಅನುಗ್ರಹವನ್ನು ಪಡೆದು ಧನ್ಯರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತಿ. ಪವಿತ್ರೇಣ ವಿಚರ್ಷಣಿಃ ಯಪ್ಪೋ ದಾಸ ಪುನಾತು ಮಾ ಪುನಂತು ಮಾ ದೇವ ಜನಾಃ ಪುನಂತು ಮನವೋ ಧಿಯಾ ಪುನಂತು ವಿಶ್ವ ಆಯವಃ ಜಾತವೇದ ಪವಿತ್ರವತ್ ಪವಿತ್ರೇಣ ಪುನಾಹಿ ಮಾ ಶುಕ್ರೇಣ ದೇವದೀದ್ಯತೆ ಅಗ್ನೇ ಕೃತ್ವಾ ಕರ್ದೋಗಂ ರಣೋ ಯತ್ತೇ ಪವಿತ್ರಮರ್ಚಿಷಿ ಅಗ್ನೇ ವಿತತಮಂತರಾ ಬ್ರಹ್ಮತೇನ ಪುನೀಮಹೇ ಭಾಭ್ಯಾನ್ ದೇವಸವಿದಃ ಪವಿತ್ರೇಣ ಸವೇನ ಚ ಇದಂ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ವೈಶ್ವದೇವಿ ಪುನತಿ ದೇವ್ಯಾಗಾತ್ ಯಸ್ಯೈ ಬಹ್ವೀಸ್ತನುವೋ ವೀತಪೃಷ್ಠಾಃ ತಯಾ ಮದಂತಸ್ಸಧಮಾದ್ಯೇಷು ವಯಜ್ಞಸ್ಯಾಮಪದಯೋರಯೀಣಾಂ ವೈಶ್ವಾನರೋ ರಶ್ಮಿಭಿರ್ಮಾ ಪುನಾತು ಪಾದಪ್ರಾಣೇನೆ ಶಿರೋಮಯೋ ಭೂಃ ದ್ಯಾವಾ ಪೃಥಿವೀ ಪಯಸಾಪಯೋಭಿः ತಥಾವರಿ ಯಜ್ಞೇ ಮಾ ಪುನೀತಾಂ ಬೃಹದ್ಭಿಸ್ತವಿತಸ್ತ್ರಿಭಿः ಪರಿಶಿಷ್ಟೈರ್ದೇವಮನ್ವಭಿः ಅಗ್ನೇ ದಕ್ಷೈः ಪುನಾಹಿ ಮಾ येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यप्पावमानीरुध्येति ऋषिभिः संभृतगं रसं सर्वगं सपोतमश्नाति सुदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकं पावमानी स्वस्य यनीः सुदुघाहि वयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्य यनीः सुदुघाहि घटश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां राजापत्यं पवित्रं स्वतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मां जातवेदामोर्जयन्त्या पुनातु भूर्भुवस्सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः. पवमानानामन्वारोहानित्यनो आरोहान् विद्वान् यजते अन्विति पवमानान् येति रोहति न पवमानेभ्यः वेति छिद्यते एषेनः असि गायत्र छन्दा इति गायत्र छन्दाः अन्विति त्वा येति रभे स्वस्ति मा आसुमिति पारय सुवर्ण इति सुवर्णः असि तृष्टुप् छन्दा इति तृष्टुप् छन्दाः अन्विति त्वा येति रभे स्वस्ति मा आसुमिति पारय सघा असि जगति छन्दा इति जगति छन्दाः अन्विति त्वा येति रभे स्वस्ति मा आसुमिति पारय इति आह एते वै पवमानानाम् अन्वारोहा इत्यनु आरोहाः तान् यः एवं
विद्वान् यजते अन्विति पवमानान् येति रोहति न पवमानेभ्यः अवेति छिद्यते यः वै पवमानस्य सन्ततिमिति सन्ततिं वेद सर्वम् आयुः येति न पुरा आयुषः प्रेति मीयते पशुमानिति पशुमान् भवति विन्दते प्रजामिति प्रजां पवमानस्य ग्रहाः गृह्यन्ते अथ वै अस्य येते अगृहीताः द्रोणकलश इति द्रोणकलशः आधवनीय इत्याधवनीयः बुधभृदिति बोधभृतान् यत् अगृहीत्वा उपाकुर्यादित्युपाकुर्यात् पवमानं विधि छिन्द्यात् तं विच्छिद्यमानमिति विच्छिद्यमानम् अध्वर्योः प्राण इति प्राणः अनुवीति छिद्येत उपयाम गृहीत इत्युपयाम गृहीतः असि प्रजापतय इति प्रजापतये त्वा इति द्रोणकलशमिति द्रोणकलशम् अभीति मृतेत् इन्द्राय त्वा इति आधवनीयमित्याधवनीयम् विश्वेभ्यः त्वा देवेभ्यः इति भूतभृतमिति भूतभृतं पवमानम् एव तत् समिति तनोति सर्वम् आयुः येति न पुरा आयुषः प्रेति मीयते पशुमानिति पशुमान् भवति विन्दते प्रजामिति प्रजां त्रीणि वा सवनानि अथ तृतीयं सवनम् अवेति लुम्पन्ति अनगुंसु कुर्वन्तः वागुंसुमित्युपागुंसुं हुत्वा वागुंसु पात्रे इत्युपागुंसु पात्रे अगुंसुम् अवास्येत्यवास्यातं तृतीयसवन इति तृतीयसवने अभिसृज्येत्यभिसृज्य अभीति शृणुयात् यत् आप्याययतीत्याप्याययति तेन अगुंसुमदित्यगुंसुमत् यत् अभिशृणोतीत्यभिशृणोति तेन ऋजीषि सर्वाणि एव तत् सवनानि अगुंसुमन्तीत्यगुंसुमन्ति शुक्रवन्तीति शुक्रवन्ति समावद्वीर्याणीति समावत् वीर्याणि करोति द्वौ समुद्रौ पितताविति विततौ चूर्यौ पर्यावर्तेते इति पर्यावर्तेते जठरा इव पादाः तयोः पश्यन्तः अतिजीयन्ति अन्यम् अपश्यन्तः सेतुना अतिजीयन्ति अन्यं द्वैति द्रधसि इति सदति इति तदीवस्ते एकः केशी विश्वा भुवनानि विद्वान् तिरोधायेति तिरहाधायेति असितम् असानः शुक्रं येति दत्ते अनुहायेत्यनुहाय जार्यै देवाः वै यत् यज्ञे अकुर्वता तत् असुराः अकुर्वता ते देवाः येदम् महायज्ञमिति महायज्ञम् अपश्यन् तम् अतन्वता अग्निहोत्रमित्यग्निहोत्रं व्रतम् अकुर्वता तस्मात् द्विव्रत इति द्विव्रतः स्यात् द्विः अग्निहोत्रमित्यग्निहोत्रम् चुक्वति पौर्णमासमिति पौर्णमासं यज्ञम् अग्निसोमीयमित्यग्निसोमीयं वसुम् अकुर्वता दास्यं यज्ञम् आग्नेयम् वसुम् अकुर्वता वैश्वदेवमिति वैश्वदेवं प्रातःसवनमिति प्रातः सवनम् अकुर्वता वरुणप्रघासानिति वरुणप्रघासान् माध्यन्दिनं सवनं साकमेधानिति साकमेधान् पितृयज्ञमिति पितृयज्ञं त्र्यम्बकानिति त्र्यम्बकान् तृतीयसवनमिति तृतीयसवनम् अकुर्वता तं येषाम् असुराः यज्ञम् अन्ववाजिकागुं सन्नित्यनो अवाजिकागुं सन्नितं न अन्ववायन्नित्यनो अवायन् ते अब्रुवन् अध्वर्तव्याः वै इमे देवाः अभूवन् इति तद् अध्वरस्य अध्वरत्वमित्यध्वरत्वं ततः देवाः अभवन् परेति असुराः यः एवं विद्वान् सोमेन यजते भवति आत्मना परेति अस्य भ्रातृव्यः भवति परिभोरिति परिभोः अग्निं परिभोरिति परिभोः इन्द्रं परिभोरिति परिभोः विश्वान् देवान् परिभोरिति परिभोः मां सह ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन सा नः पवस्व सं गवे सं जनाय सं अर्वते सं राजन् ओषधीभ्य इत्योषधीभ्यः अच्छिन्नस्य ते रयिपत इति रयिपते सुवीर्यस्य
सुवीर्यस्येति सुवीर्यस्य रायः वोढस्य ददितारः स्याम तस्य मेरास्वा तस्य ते भक्षीय तस्य ते इदम् उदिति मृजे प्राणायेति प्राणाय मे वर्षोदा इति वर्षः दाः वर्चसे भवस्व अपानायेत्यपानाय व्यानायेति व्यानाय वाचे दक्षक्रतुभ्यामिति दक्षक्रतुभ्यां चक्षुर्भ्यामिति चक्षुभ्यां मे वर्षोदाविति वर्षः दौ वर्चसे अवेधां श्रोत्राय आत्मने अङ्गेभ्यः आयुषे वीर्याय विष्णोः इन्द्रस्य विश्वेषां देवानां जठरम् असि वर्षोदा इति वर्षः दाः मे वर्चसे भवस्व कः असि कः नाम कस्मै त्वा आकाय त्वा यं त्वा सोमेन अतितृपम् यं त्वा सोमेन अमीमदं सुप्रजा इति सुप्रजाः प्रजयेति प्रजया भूयासं सुवीर इति सुवीरः वीरैः सुवर्चा इति सुवर्चाः वर्चसा सुपोष इति सुपोषः पोषैः विश्वेभ्यः मे रूपेभ्यः वर्चोदा इति वर्चः दाः वर्चसे भवस्व तस्य मे रास्व तस्य ते भक्षीय तस्य ते इदम् उदिति मृजे बुभूषन् अवेति ईक्षेत एषः वै पात्र्यः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः येनं तृप्तः भूत्या अभिदीपवते ब्रह्मवर्चस काम इति ब्रह्मवर्चस कामः अवेति ईक्षेत एषः वै पात्र्यः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन अभिदीपवते आमयावि वेति ईक्षेत एषः वै पात्र्यः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः आयुषा अभीति भवते अभिचरन्नित्यभिचरन् अवेति ईक्षेत एषः वै पात्र्यः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः प्राणापानाभ्यामिति प्राण अपानाभ्यां वाचः दक्षक्रतुभ्यामिति दक्षक्रतुभ्यां चक्षुर्भ्यामिति चक्षुभ्यां श्रोत्राभ्याम् आत्मनः अङ्गेभ्यः आयुषः अन्तः एति ताजक् प्रेति धन्वति स्व्यः स्वस्तिः विघन इति विघनः स्वस्तिः परशुः वेदिः परशुः नः स्वस्तिः यज्ञाः यज्ञकृत इति यज्ञकृता सते मा अस्मिन् यज्ञे उपेति क्वयध्वम् उपेति मा द्यावा पृथिवी इति द्यावा पृथिवी क्वयेत उपेति आस्तावैत्या आस्तावः कलशः सोमः अग्निः उपेति देवाः उपेति यज्ञः उपेति मा होत्राः उपहव इत्युपहवे क्वयन्ताः नमः अग्नये मखग्न इति मखग्ने मखस्य मायसः अर्यात् इति आहवनीयमित्याहवनीयम् उपेति तिष्ठते यज्ञः वै मखः यज्ञं वावसः तत् अहन्ने तस्मै एव नमस्कृत्येति नमः कृत्या सदः प्रेति सर्पति आत्मनः अनार्चे नमः रुद्राय मखघ्न इति मखघ्ने नमस्कृत्येति नमः कृत्या पाहि इति आग्निध्रमित्याग्निध्रं तस्मै एव नमस्कृत्येति नमः कृत्या सदः प्रेति सर्पति आत्मनः अनार्चे नमः इन्द्राय मखघ्न इति मखघ्ने इन्द्रियं मे वीर्यं मा निरतिवधिः इति
होत्रियम् आशिषमित्या आशिषं ये वा एताम् एति शास्त्रे इन्द्रियस्य वीर्यस्य अनिर्घातायेत्यनिः घातायाः वै देवताः सदसि आर्तिम् आर्पयन्तीत्या अर्पयन्ति यः ताः विद्वान् प्रसर्पतीति प्रसर्पति न सदसि आर्ति नमः अग्नये मघग्न इति मघग्ने इति आह एताः वै देवताः सदसि आर्तिम् येति अर्पयन्ति ताः यः एवं विद्वान् प्रसर्पतीति प्रसर्पति न सदसि आर्तिं येति ऋच्छति दृढे इति सः स्थिरे इति समीचि इति मा अगम्हसः पातं सूर्यः मा देवः दिव्याद् अगम्हसः पातु वायुः अंतरिक्षाद् अग्निः पृथिव्याः यमः पितृभ्य इति पितृभ्यः सरस्वती मनुष्येभ्यः देवीति द्वारौ मा समिति ताप्तम् नमः सदसे नमः सदसः पतये नमः सखीनां पुरोगानामिति पुरः गानां चक्षुषे नमः दिवे नमः पृथिव्यै अहे दैधिसव्या उदिति अतः तिष्ठ अन्यस्य सदने सीद यः अस्मत् पाकतर इति पाकतरः उदिति निवत इति निवतः उदिति उद्वत इत्युद्वतः च पादं मा द्यावा पृथिवी इति द्यावा पृथिवी अद्य अह्ना सदः वै प्रसर्पन्तमिति प्रसर्पन्तं पितरः अनुप्रेति सर्पन्ति ते एनम् ईश्वराः इगंसितोः सदः प्रसप्येति प्रसप्य दक्षिणार्थमिति दक्षिणार्थं परेति ईक्षेत एति अगन्त पितरः पितृमान् इति पितृमान् अहं युष्माभिः भूयासं सुप्रजस इति सुप्रजसः मया आयूयं भूयास्त इति तेभ्यः एव नमस्कृत्येति नमः कृत्य सदः प्रेति सर्पति आत्मनः अनार्चे भक्षयेति हि मा येति विषा दीर्घायुत्वायेति दीर्घायुत्वाय सन्तनुत्वायेति सन्तनुत्वाय रायः पोषाय वर्चसे सुप्रजास्त्वायेति सुप्रजाः त्वाय येति हि वसो इति पुरो वसो इति पुरः वसो प्रियः मे हृदः असि अश्विनोः त्वा बाहुभ्यामिति बाहुभ्यां सख्यासं नृचक्षसमिति नृचक्षसं त्वा देव सोम सुचक्षा इति सुचक्षाः अवेति ख्येषं मन्द्रा अभिभूतिरित्यभिभूतिः केतुः यज्ञानां वाग्जुषाणा सोमस्य दृप्यतु मन्द्रा स्वर्वाचि दिशु अर्वाचि अदितिः अनाहतशीर्ष्णीत्यनाहतशीर्ष्णि वाग्जुषाणा सोमस्य दृप्यतु येति विश्वचर्षण इति विश्वचर्षणे शम्भोरिति शम्भोः मयो भूरिति मयः भूः स्वस्ति मा हरिवर्णेति हरिवर्ण प्रेति चराकृत्वे दक्षाय रायः पोषाय सुवीरदाय इति सुवीरदायै मा राजन् वीति विभिषः मामे हार्दिद्विषावधिषणे सुष्माय आयुषे वर्चसे वसुमद्गणस्येति वसुमद्गणस्य सोमा देवते मतिविद इति मतिविदः प्रातःसवनस्येति प्रातः सवनस्य गायत्र छन्दस इति गायत्र छन्दसः इन्द्रवीदस्येति इन्द्रवीदस्य नरासगंसवीदस्येति नरासगंसवीदस्य पितृवीदस्येति पितृवीदस्य
राशकुंसा पीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपाहूतस्य उपहूत इत्युपाहूतः भक्षयामि आदित्यवद्गणस्येत्यादित्यवद्गणस्य सोमा देवते मतिविद इति मतिविदः तृतीयस्य सवनस्य जगति छन्दस इति जगति छन्दसः इन्द्रपीतस्येति इन्द्रपीतस्य नराशकुंसपीतस्येति नराशकुंसपीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपाहूतस्य उपहूत इत्युपाहूतः भक्षयामि येति प्यायस्व समिति येतु ते विश्वतः सोमा वृष्णियं भवावाजस्य सङ्गथ इति साङ्गथे हिन्वा मे गात्रा हरिवैति हरिवः गणान् मे मा वीति तीदृशः शिवः मे सप्तर्षीनिति सप्तर्षीन् उपेति तिष्ठस्व मा मे अवाङ्नाभिम् अतीति गाः अपामा सोमम् अमृताः अभूमा अदस्माज्योतिः अविदामा देवान् किम् अस्मान् कृणवत् अरातिः किम् ओदूर्तिः अमृतामर्त्यस्य यत् मे आत्मनः मिन्दा अभूत् अग्निः तत् पुनः येति अहाः जातवेदा इति जातवेदाः विचर्षणिरिति विचर्षणिः पुनः अग्निः चक्षुः अदात् पुनः इन्द्रः बृहस्पतिः पुनः मे अश्विना आयुवं चक्षुः येति दत्तम् अक्ष्योः इष्टयजुष इति इष्टयजुषः ते देवा सोमा सुतस्तोमस्येति स्तुतस्तोमस्य श्रीगुरुभ्यो नमः हरिः ओम् उद्भ्रान् प्रकद्योतसोम्यं मध्याय ददत्यज्ञपात अविकृतम् पातादुष्टोजो अभिरक्षादत्तना प्रजापो पोषपुरुधा विराजते उदत्यं जातवेदसं देवं वाहन्ति केतवाः दशे विश्वाय सूर्यं येनापावकचक्षसा भुरण्यं दञ्जनाव अनु तं वारुणपश्यसि देव्या अध्वर्यो आगातग् रथेन सूर्यध्वजा मध्वा यज्ञगमं जाते तं रत्नधाजं वेणश्च अदयच्छित्रं देवानाम् आन इलाभिर्विततेऽडतस्तविश्वानारस्य पिता देवजतो अपि यथा जुवानो मत्सदानो विश्वं जगादपि पित्वेमानेषा यदत्तगच्छावित्रगन्नुतगाभिसौर्या सर्वं तदेन्द्रदेवते तरणर्विश्वधर सदोज्जदष्कृतादसौर्या विश्वमाभाशिरोचनम् तत्सूर्यस्य देवत्तं तन्माहित्वं मध्यागतोर्विता तग्गसञ्जाभारा
यदेतयुक्त हरितस्तदत्तदाद्रात्रीवासत्तरुदेशिमस्मै तन्मित्रस्य वरो न विचक्षे सूर्योरूपं गणते द्यौरुपस्ते अनन्तमन्यद्रथादस्य पादकष्टमन्यद्धरितः सम्भारन्ते वन्महा आसि सूर्यबला आदित्यमहा आसि महस्ते ततो माहिमापानस्य ते ददे एव महा आसि वत्सो अर्यस्वभास महा आजसत्रादे एव महा आसि अन्नादेवानामचर्यपुरोहिता विभज्य दरदाभ्यम् राजन्त इव शौर्यं विश्वे चन्द्रस्य पक्षता वसो निजाते दरामान ओजसा प्रतिभागं न देदिमा अद्यादे एव उदेता सूर्यस्य नरग् आसप्रभृता निरावद्यात् तन्नो मित्रो वरुणो मामहन्तमदे दश्यन्त पृथिवीव तद्यौः आकष्टेन रजत वर्तमानो निवेदयन्नमृतं मर्त्यञ्च हिरण्यजेन तवितारतेन देवो जातिभुवनानि पश्यन् समास्त्वाग्नरतवो वर्धयन्तु संवत्सरारिषायो जाने सद्य सन्दिव्येन दिधिरोचनेन विश्वाभाहि प्रतिसत्यतस्रः संचेद्स्वाग्ने प्रजाबोधयैनमुच्चादिष्टमहते सौभागाय माचारुषुदपदत्तादे अग्ने ब्रह्माणस्ते सन्तमान्ये वामग्ने वृणते ब्राह्मण मे शिवो अग्ने संवराणे भवानः सपत्र आनो अभिमाददिज्जद्वेगजाहिक्यप्रायच्छन् इहैवाग्ने अदेदारयारयम्मात्वा निक्रन् पौर्वजतो निकारिणाः क्षत्रमग्ने सुयमामत्ततुभ्यापसत्ता वर्धतान्ते अनिष्टतः क्षत्रेण अग्ने स्वायः सग्गरावच्चमित्रेण अग्ने मित्रधेयतस्व सजातानां मध्यमस्थाय धिराज्ञामग्ने विहव्यो दिदिः अतिनिह अतिश्रद्धो चजत्यमत्यरातिमग्ने विश्वाक्यग्ने दुरितातगत्वातात्मं भ्यग्गसकवेरग्गरजिन्दाः अनादृश्यो जातवेदा अनक्षतो विराडग्ने नक्षत्रवृद्धेदिः विश्वासा प्रमुञ्जन्मानोषेर्भयत्सिवापेरद्यपरे पाहिनो वृदे प्रगल्पते तपितर्बोधयेनङ्गसग्गसेतं चिच्चन्तराङ्गसग्गशेषाधि वर्धयेनं महते सौभागाय विश्वाय नमनो मदन्तु देवाः अमुत्र भूयातदयद्यमत्य प्रगल्पते अभिधत्ते रमुञ्जः प्रत्योगतामच्युनामृत्युमत्माद्देवानामग्ने विडजादतेभिः उद्वयन्तमादत्परित्वपश्यन्त उत्तारम् देवं देवत्राचौर्यमघन्मज्योतिरुत्तमम् आनो भद्रागता वोयन्त विश्वतो दब्दासो अपारेदात उद्भिदाः देवानो यदा ततमिन्द्रदसन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासो मतर्रोजो यतां देवानाग्गरादरभिनो निवर्तताम् देवानाङ्गदक्यमुपदेमाभयं देवानाय प्रतिरन्तु देवते तान् पूर्वजान् विदाहुमहे वयं भगं मित्रमदेतं दक्षामश्रदम् अर्यमणं वरो नगतो मामच्चिनादरद्दतेरन्तुपगामयत्करते तन्नो वादो मयो भुवातपेषजं तन्माता पृथिवे तत्पिता द्यौः तद्ग्रावानस्तो मदतो मजो भुवत्तदज्जनाचरतं दृष्ट्यायुवं तमीशानं जगतत्तत्पतिं धियञ्जन्नमपते ओमहे वयं पूषाणो यथा वेदमसद्वृधे रक्षिता पायुरतब्जस्वस्तये स्वस्तिरयन्द्रो वृद्धस्रावा स्वस्तिरं पूषा विश्ववेदाः स्वस्तिरन्ताक्षो अरिष्टनेमिन् स्वस्तिरो बृहस्पतिर्दधातु ऋषादस्वामरतप्रत्ये मातरस्तु भयावानो विदधे जग्मायः अग्नजग्वामनावत्सौरादत्तो विश्वेनो देवा अवदागामन्यः भद्रं कर्णे विष्णुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः
स्थिरैरङ्गैस्तट्टवाग्रस्तनोभिर्व्यासेमदेवहेतं यदायोः तदमिन्नसरदो अन्ते देवायत्राणचक्राजरथं तनूनाम् पुत्रादो यत्र पितरो भवन्ति मानो मद्यारेर्हताजर्गन्तः अदेतिद्यौरदेतिरन्तरिक्षमदेतरमाता पिता पुत्रः विश्वे देवा अदेति पञ्चजना अदेतिर्जातमदेतिर्जनित्वाम् यचं वाचं प्रपद्ये मनो यज प्रपद्ये सामप्राणं प्रपद्ये चक्षुश्रोत्रं प्रपद्ये वागोजगोजमयप्राणापानौ अन्मे अच्छिद्रं चक्षुषो गदायच्चमनातो वादे तृण्णं प्रगत्पतर्मे तद्ददातु तन्नो भवतु भुवानद्वयत्पतेः कया नक्षत्र आभो वधूते तदा वृतस्सखा कया तिष्ठया वृता तत्त्वा तत्त्वमदानां मग्गतिष्ठो मच्छदं ददः दृग्वाचिदारुजेवसो अभीषणञ्चके रामविदाचारतॄणां ततं भावास्युतिभिः कया त्वन्नावोत्याभिप्रमन्दसे वृषन्न कया स्तोतृभ्याभर इन्द्रो विश्वराजते तन्नो स्तुध्यपदे संजतोत्पदे तन्नो मित्रसंवरो न तन्नो भवत्तर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णोरुक्रमः तन्नो वातपवताग्सन्नस्तपदसूर्याः तन्न कनिकदद्देवपर्जन्यो अभिवर्षत अहानसम्भावन्तरसङ्गरात्रिप्रतिधीयताम् श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् प्रदेश्मागस्तेजस्वानादपग्रस्तपन्नभितपन्ने रोचनो रोचमानः शोभनः शोभमान कल्याणः వంతురాలు ఈయల మేల్మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయల మేల్మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయల మేల్మంగా కుటుకలదానికి కోరి
नक्षत्रा भूवदूते सदा वृदः सखा कया च चष्टया वृता कस्त्वा सत्यो मदानां मग्गदिष्टो मत्सदन्दासः प्रह्लादेदारजे वसो अभीषणस्तके नामविताचारत्रेणां रतं भावास्योतिभिः कया त्वन्नावोत्याभिप्रमन्दसे वृषन्न कया स्तोतृभ्याभारा इन्द्रो विश्वस्य राजते सन्नो अस्तुद्धिपते संचतुष्पदे सन्नो मित्रः संवरो नस्तन्नो भवत्तुर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णोरुक्रमः सन्नो वातपवताग् सन्नस्तपतु सूर्याः सन्न कनकतद्देव पर्जन्यो अभिवर्षतो अहानि सम्भवन्तु नश्चरात्रिप्रतिधिजताम् सन्नायन्द्राग्ने भावतामवोऽभिसन्नयन्द्रावरो नारतोऽव्याम् सन्नायन्द्रापूषणा वाजततोथमिन्द्रातो मासुपिताय संयोः तन्नो देवेरपेट्टाय आवो भवन्तु पितय संयोरभिश्रावन्तु नः शोना पृथिविनो भवानक्षरान् वेदानि यच्छानः सर्वासप्रदाः पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो ययं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुभद्रे च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा జల నిధిలోని పసనైన మీగడ పాల జల నిధిలోని పసనైన మీగడ పాల జల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన పాల జల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన
నీలవర్ణు 130 నిండిన నిధానమవై నీలవర్ణు 130 నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవౌమా ఏలేవు లోకములు మమ్మేలవౌమా అమ్మా జయలక్ష్మి వరలక్ష్మి సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివౌమా చందురుతోడ పుట్టిన సంపదల మెరుగవు కందువ బ్రహ్మల కాచే కల్పవల్లివో చందురుతోడ పుట్టిన సంపదల మెరుగవో కందువ బ్రహ్మల కాచే కల్పవల్లివో అందిన గోవిందునికి అండని తోడు నీడై అందిన గోవిందు